ॐ पापोऽहं पापकर्माहं पापात्मा पापशम्भवः पाहि मां सर्वदेव सर्वपापोहरुद्भव त्राहि मां पुण्डरीकाक्ष सर्वपापो। ॐ हर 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 महादेव शिवशङ्कर शम्भो कैलाशपतिनाथ महाराज। पापोऽहं पापकर्माहं पापानाथ पापशम्भव पाहि मां सर्वदा देवा सर्वपापहरोद्भवः। ॐ पापोऽहं पापकर्माहं पापानाथ पापशम्भव त्राहि मां पार्वतीनाथ सर्वपापोहरोद्भव सर्वदुःखो हरोद्भव दुःखहर दारिद्र्यहर भयहर रोगहर कष्टहर कालहर नमः पार्वती पदय हर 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 महादेव। जो ये मंत्र है पापोहम पाप कर्महम, यहाँ जो लिखा हुआ रुद्रेष्ट अध्याय में पापोहम पाप कर्माहम पापात्मा पाप शंभव पाहि मां सर्वदा देवा सर्व पाप हरोद्भव। यहाँ पे हम पाप पाहि मां सर्वदा देवा की जगह हम ये भी बोल सकते हैं पाहि मां पार्वती देवा, जो पार्वती की देव हैं महादेव, पार्वती पति के देव हैं महादेव, वो भी हमारे दुख और पापों को निवारण करें। पापोहम पाप कर्माहम पापानाथ पाप शंभव त्राहि मां पुण्डरीकाक्ष, पुण्डरीकाक्ष भी बोलते हैं, त्राहि मां पुण्डरीकाक्ष सर्व पापो हरोद्भवः। पापोहम पाप कर्माहम पापात्मा पाप शंभव पाहि मां सर्वदा देवा सर्व पाप हरो भव। भगवती श्याम शिवाय नमः।